श्री गणेशाय नमः। श्री गुरुभ्यो नमः। श्री सरस्वत्यै नमः। राष्ट्रीय संस्कृत संस्थान डेल्ही। संभाषणं प्रथमदीक्षा। गृहिण्योः संभाषणं द्वितीयम्। शीला। हरिः ओं गीते। अस्ति किं गृहे? गीता। ओहो शीले, किं भोः दर्शनमेव दुर्लभम्। कुत्र गतवती आसीत्? कुत्रापि न गता अहं, गृहे एव आसम्। 15 दिनेभ्यः बहूनि कार्याणि। भवती अपि न आगतवती खलु? अहं, मम भगिनी परिवारः, मम पुत्री च तिरुपतिं गतवन्तः आस्म। तत्र अस्माकं गृहस्य पूजा आसीत्। तत्र तु जनानां सम्मर्दः एव आसीत्। तत्सर्वं समाप्य ह्यः एव आगताः। मम गृहे पुरातनानि कानिचित् भग्नानि नष्टानि च वस्तूनि आसन्। तानि विक्रीय अन्यानि नूतनानि वस्तूनि आनीतवन्तः स्मः। तदेव कार्यम्। तद्दिने आपणगमनसमये मार्गे भवत्याः पुत्रः मिलितवान् आसीत्। सः उक्तवान् यत् मम जनन्याः गृहे बहूनि कार्याणि इति। स्वीकरोतु प्रसादं। सुशीला अपि नास्ति नगरे इति मन्ये। सा तु नगरे एव अस्ति। ह्यः मम गृहम् आगता आसीत्। एवम् आगच्छतु सा, सम्यक् तर्जयिष्यामि ताम्। अहम् आगच्छामि। अद्य मम गृहं प्रति मम माता आगच्छति। सा 6 दिनानि अत्रैव वासं करिष्यति। अतः सप्ताहं यावत् नागच्छामि। तिष्ठतु भोः, सर्वदा भवत्याः त्वरा किञ्चित् तिष्ठतु। नैव, भवती अन्यथा मा चिन्तयतु। आगच्छामि पुनः। अस्तु, तर्हि पुनर्मिलावः। धन्यास्मि। स्वस्ति।